ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अन्तस्थवर्णादि धातूनां तुमनन्तरूपाणि समाप्तानि अद्य ऊष्म वर्णादि धातूनां रूपाणि पश्यामः। ऊष्मवर्णाः के वर्णाः ऊष्माः ऊष्मवर्णाः? Pavarga. अवर्ग 1 second. ऊष्मवर्णाः ऊष्म Okay. इत्युक्ते सिबिलेन्स् Okay. नाट् पवर्ग। कति ऊष्मवर्णाः सन्ति भाषायां? 4. Sh, sar, hal. Volume is feeble. Sh, sa, ha. इति चत्वारः ऊष्मवर्णाः सन्ति। तेषु श श स एते त्रयः कठोर महाप्राण ऊष्मवर्णाः। हकारः सः मृदु ऊष्मान ऊष्मवर्णाः एते सर्वे महाप्राणाः एव। ऊष्मवर्णेषु अल्पप्राणः नास्ति, सर्वे महाप्राणाः एव। तेषु प्रथमवर्णः अस्ति शकारः। इदानीं शकारादिधातूनां रूपं पश्यामः। शक् शक्धातु शक्नोति शक्धातु अनिट् धातुः तस्य रूपं शक्तुं। शङ्क शङ्का आशङ्का डौट् सन्देहः इत्यर्थः शङ्क्। सेट् शङ्कितुं। शंस् प्रशंस शंसा शंसति शंसा शंसि तुम सेट् प्रशंसितुं
पूर्वक शप शप्तुम कस शप्तुम शम शम धातुः तस्य रूपं किम् सेट् वा अनिट् वा सेट् शमितुं न तु शमितुम् सेट् एव अनुनासिकान्त धातूनां जलादिप्रत्यये परे दीर्घः आदेशः भवति इति नियमः अस्ति। अनुनासिक चिन्तयामि अनुदातोपदेश तदेव सूत्रं 6437 जलादि, किन्तु तत्र जलादि किति ङिति प्रत्यये परे तत्र तु लोपः भवति, न तु दीर्घः। दीर्घः शमामष्टानां शनि शम धातुः तुदादिगणे द्विवादिगणे वर्तते। शमामष्टानां शनि तेन तस्य शाम्यति शाम्यतः शाम्यन्ति इति रूपं लट् रूपम्। शमादि अष्टधातवः शमादि अन्तर्गणे वर्तते, तेषां रूपं शाम्यति शाम्यतः शाम्यन्ति इति। शान्तः एतत् शान्तः शान्तिः एतानि रूपाणि अपि अस्मदातोः एव भवति। अतः शम धातोः चिन्तयामि अन्यसूत्रं तत् एतत् अनुनासिकस्य पीजलोः ङिति तेन यदा क्विप् प्रत्ययः अथवा जलादि कित् प्रत्यये परे अनुनासिकस्य पीजलोः इति सूत्रेण शम शाम भवति। तत्र पश्यतु कुत्रचित् लिखामि शम केचित् धातवः सन्ति अनुनासिकान्तधातवः, तेषां कृते विशेष सूत्राणि सन्ति। शम दम श्रम नमपि नम गम इत्यादयः। एतेषु श्रम दम श्रम एते द्विवादिगणे वर्तते, नम प्रथमगणे गमपि। शम प्लस जलादि किति प्रत्यये परे उदाहरणार्थं त रूपं, जलादि किति प्रत्यये परे शान्त तस्य तदा तस्य पश्यतु तस्य तथा रूपं भवति शान्त दम दान्त शान्तो शान्तो दान्तो इति बृहदारण्यकोपनिषदि अस्ति किल। श्रान्त अत नत गत। कः भेदः इति पृच्छेत्। गणभेदः गणेषु स्वरभेदः। एते धातवः अनुनासिकान्ताः अनुदात उपदेश धातवः। अतः जलादिकित् ङित् प्रत्यये परे अनुनासिकस्य लोपः भवति। 6437 सूत्रमस्ति। अनुनासिकान्त अनुदात उपदेश, अनुदात इत्युक्ते स्वरः, अनुदात उपदेश धातुपाठे उपदिष्टाः तेषां धातूनाम् अनुनासिकधातूनां स्वरः अनुदातः भवति। तेषां तेभ्यः धातुभ्यः यदि जलादिकित् प्रत्यये परे अनुनासिकस्य लोपः भवति। अतः एव नतः, तद्वत् एव मन् मतः
मन प्लस त मतः भवति। नम प्लस त अथवा यदि तिन् प्रत्यय श्रीलिंग प्रत्ययं योजयित्वा तर्हि नति, नमस्कारः नति, तत्र गति, मति, मति मति शब्द, मति मति मतयः इति रूपाणि। किन्तु एते धातवः शब्दम् इत्यादयः, एते धातवः अपि अनुनासिकान्तधातवः, किन्तु तत्र नकारस्य लोपः न भवति। इत्युक्ते ते न तु अनुदात उपदेशधातवः, अनुदात उपदेश भिन्नधातवः, अतः तेषाम् अनुनासिकस्य लोपः न भवति। किन्तु यदा जलादि किति इति प्रत्यये परे दीर्घत्वं विधीयते, दीर्घत्वम्, अतः शान्तः धातोः दीर्घत्वं, धातोः दीर्घत्वम् इत्युक्ते यस्मिन् धातु यः अच्वर्णः अस्ति तस्य दीर्घत्वम्, अकारः अस्ति अतः आ इति, दा शा इति। अनन्तरम् अकारस्य अनुस्वारादेशः, अनुस्वारस्य परस्वर्णः, तेन शान्त दन्त शान्त इति रूपाणि। एतद् भेदम् अवगन्तव्यम्, भेदः अस्ति किल, सम्यक् अवगन्तव्यः। इदानीम् अत्र त्वा तुमन् प्रत्ययः अस्ति, एतेषां धातूनां तुमनन्तरूपाणि नम् प्लस् तुम् दृष्टम्, नम् धातोः नम् प्लस् तुम् न पूर्वमेव दृष्टम्, नम् प्लस् तुम् नम् धातु अनिट् धातुः, तेन रूपं वदतु। नम् प्लस् तुम् नन्तुम् किल, नन्तुम् नमनं कर्तुम् इत्यर्थः। तत्र पूर्वं दृष्टं गम् गन्तुम्, मन् मन्तुम्। दम् धातु, दम् अपि चिन्तयामि पूर्वं दकारादि धातु, दकारादि धातु धातु ततो दृश्यते इति। दम् धातु, तत्र धातु दम् धातुः सेट् धातुः, तस्य रूपं किं, दम् प्लस् तुम्, दमितुं, तस्य रूपं गमितुं, दमितुं वा दामितुं वा, उपधा दीर्घत्वं भवति वा? Sate, if it is sate, then not jaladi, no Guruji. इट् इस् नाट् जलादि। यदि सेट् भवति तर्हि कथम् उपधा दीर्घत्वं भवति? न तु प्रत्ययः अपि, न तु ता प्रत्ययः, कित् प्रत्ययः, अतः शम् प्लस् तुमुन् सेट् न, सेट् धातुः, अतः जलादि नास्ति, जलादि नास्ति, कित् अपि नास्ति, कित्वमपि नास्ति। जलादि किति प्रत्यये परे एव दीर्घत्वम्, अत्र न तु जलादि न तु कित्वमपि, अतः उपधायाः दीर्घत्वं भवति वा? न भवति। तेन शमितुं, तद्वदेव दमितुं श्रमितुम् इति रूपम्। अवगम्यते? अतः शम् धातोः रूपं शमितुं, सेट्। अनन्तरं शास् धातुः, शास् शासने, शासितुं, सेट्। शिक्ष् धातु, आत्मनेपदी, शिक्षते शिक्षेते, शिक्षितुं, शिक्षितुं, टु लर्न्, शिक्षितुं पठितुं। शी धातु, शीन् शयने, शेतुं, सेट् धातु, शयितुं, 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 शे अनन्तरम् इतुं, शै शयितुम्, सन्धिकार्यं कृत्वा शयितुम् इति रूपम्। शुच् धातु, सेट्, शोचितुं, शोचितुं,
शुद्ध धातु अनिट शुद्ध जश्यन्त धातु तकारादि प्रत्ययः परः धत्वं भवति दत्वं तकार धुम् भवति धुम् कृत्वा अनन्तरं जष्टुं जेन शु शो शु अपि शो भवति किल शुद्धं शोद्धुम् शुभ धातु सेट शोभितुं शोभितुं शोभा शोभितुं श्री धातु प्रायः आंग पूर्वक आश्री आश्रितुं आश्रयितुं आश्रयितुं प्रायः एषः धातुः आंग पूर्वकः भवति आंग प्लस श्री आश्रयितुं श्रु धातु श्रवणे श्रु श्रोतुं श्रोतुम् अनिट् धातु श्लिष् धातु श्लेष्टुं श्लेष्टुं श्लेष्टुम् श्वस् धातुः श्वसितुं श्वसितुम् किल श्वसितुम् अनन्तरं सकारादि धातुः तत्तु पश्यामः इदानीं त्वा रूपं त्वन्त रूपाणि तत्र इट् आगम व्यवस्था निष्ठा प्रत्ययवत् अत्रापि विशेष नियमाः सन्ति वयं जानीमः एतत् यदि धातुः सेट् प्रत्ययः अपि बलादि आदधातुक तर्हि इट् आगमः नो चेत् न किल अत्र इट् आगम व्यवस्था एतदपि एतावत् विभजनं कृत्वा पश्यामः यथा अजन्तधातूनाम् अजन्तधातवः अलन्तधातवः इति अजन्तधातोः विषये अजन्तधातोः इट् भवति वा न भवति इति दृष्ट्वा विभजनं कृत्वा तद्वत् अलन्तधातोः अपि अत्र श्री इकारान्त तथा उगन्त अजन्त किल परस्य कित् प्रत्ययस्य इट् आगमः न भवति त्वा प्रत्ययः कित् प्रत्ययः किल अतः इट् आगमः न भवति इति प्रथम नियमः दृष्टवन्तः इदानीं तद्वत् केचित् विशेषधातवः सन्ति पश्यामः यथा एतत् केन सूत्रेण अत्र सूत्रम् अपि लिखामि 7211 अनन्तरं अत्र पश्यतु जुरु धातुः अस्ति जुरु धातोः तथा व्रश् धातोः परस्य त्वा प्रत्ययस्य इट् आगमः भवति वा न भवति न भवति न भवति जुरु धातुः पश्यतु जुरु ऋकारान्त धातुः सेट् वा अनिट् वा
तत्र कारिकायाम् उक्तं किम् उक्तं कारिकायां पश्यतु निष्ठा कृत् व्यवस्था इत् व्यवस्था कृपया अत्र पश्यतु किम् उक्तमिति ऊकारान्त ऋकारान्त Set. ऋकारान्त जृ ऋकारान्त सेट् वा निट् वा Set. सेट् पुनः सेट् इति किमर्थं वक्तव्यं सेट् एव किन्तु इट्टागमः न भवति जृ धातोः यद्यपि जृ धातुः सेट् धातुः तथापि त्वा प्रत्ययपरे अनिट् भवति तद्वत् व्रश्च धातुः अलन्त चकारादि चकार अत्र अस्ति वा व्रश्च धातुः Nasti. अतः धातुः सेट् वा निट् वा Sit. सेट् अतः जृ धातुः अपि सेट् व्रश्च धातुः अपि सेट् जृ धातुः अपि सेट् व्रश्च धातुः अपि सेट् एव अतः इट् आगमः भवति एव किल इट् आगमः भवति इति किमर्थम् उक्तम् जृ तथा व्रश् धातोः त्वा प्रत्यये परे इट् आगमः भवति त्वा प्रत्यये परे इट् आगमः भवति इत्युक्ते त्वा प्रत्ययः कित् प्रत्ययः त्वा प्रत्यये परे इट् आगमः भवति जृ धातोः व्रश् धातोः अन्येषां प्रत्ययानां कृते इट् आगमः न भवति तदेव अर्थः जृ धातुः तथा व्रश् धातुः यद्यपि सेट् धातुः इट् आगमः भवति एव पुनः इट् आगमः इति किमर्थम् उक्तम् सेट् धातुः एव पुनः इट् आगमः भवति इति किमर्थं वक्तव्यम् इट् भवति एव त्वा प्रत्यये इट् आगमः भवति एव अत्र पश्यतु किम् उक्तं प्रथमं श्री तथा उक् जृ धातुः उगन्त धातुः वा न वा वदतु उगन्त धातुः एव पूर्वं किम् उक्तम् इट् आगमः न भवति इति उक्तम् अत्र किम् उक्तम् इट् आगमः भवति इति उक्तम् अवगम्यते तद्वत् व्रश्च धातुः पश्यतु धातु व्रश्चू इति धातुः ऊदित् धातवः तत्र पुनः पश्यतु ऊदित् धातवः ऊदितः व्रश्चु ऊदित् धातवः किमुक्तम् अत्र फॉलोइंग धातुस् आर वेट के धातवः वेटः स्वरति सूति स्तूयति दूञ् धातु अनन्तरम् ऊदित् धातवः ऊकारः इत्वर्णः कति धातवः 24 धातवः सन्ति अक्षु तक्षु तक्षु अत्र व्रश्चु धातुः अपि अस्ति ओ व्रश्चु अस्ति वा चेदने अस्मात् धातुः एव वृश्चः इति पदं सिद्ध्यति एषः धातुः वदतु इट् वा अनिट् वा वेट् किल ऊदित् धातवः ऊदितः धातवः वेट् इति उक्तम् इत्युक्ते इट् आगमः विकल्पेन भवति किन्तु अत्र किम् उक्तम् व्रश् धातुः परस्य इट् त्वाप्रत्यये परे त्वाप्रत्ययस्य इट् आगमः भवति एव रैट् अंडर्स्टैंड अवगम्यते यस् आर् नो ओके अत्र लिखामि पश्यतु जृ धातुः उगन्त धातुः
पूर्वेण निषिद्धं पूर्वेण निषिद्धं पुनः इट् प्राप्यते। अवगम्यते? जुधातु पूर्वेण पूर्वेण इत्युक्ते पूर्वसूत्रेण 7211 पुनः इट् विहितः। वृश् धातुः विषये वृश्चु उदित ओ वृश्चु तदेव धातुः। धातुः ऊदितः धातुः ऊदितः धातुः ऊदितो वा इति सूत्रेण वेट भवति। धातुः वेट् भवति किन्तु त्वा प्रत्यये परे त्वा विषये त्वा प्रत्यये किन्तु त्वा कृते अनिट् सारी इट् एव भवति। इट् भवति एव। अवगम्यते? अंडर्स्टैंड? किन्तु त्वा प्रत्ययस्य कृते इट् भवति एव। इदानीं तृतीय थर्ड पॉइंट पूङ् इति धातुः अस्ति। पूङ् धातुः पूङ् धातोः परस्य त्वा प्रत्ययस्य अत्र पश्यतु। पूङ् धातुः दृष्ट्वा त्वा प्रत्ययस्य किं भवति इति पश्यतु। निष्ठा प्रत्ययविषये पूङ् धातुः अत्र अस्ति वा अथवा अन्य डाक्युमेंट? ओके पूङ् धातुः तत्र किं पूङ् धातुः ओम अस्ति तत्र एव अस्ति चिन्तयामि। पूङ् इति ऊकारान्त धातुः। अत्र किम् उक्तम्? ऊकारान्त धातवः सेट् किल? Guruji, Poong. Okay, the Nga is it. इत् लेटर् इत् वर्णः पूङ् Okay. एव। पूङ् नित्वात् आत्मनेपदी धातु। ऊकारान्त धातवः सेटः किल? ऊकारान्त धातवः सेट् धातुः। अतः सेटः इत्युक्ते अतः किं भवति? अत्र पूङ् धातोः इट्टागमः भवति एव किल? यः इट्टागमः विहितः सः त्वा प्रत्ययस्य विषये निष्ठा प्रत्ययस्य अपि निष्ठा प्रत्ययस्य अपि प्रत्ययस्य च इट् आगमः वैकल्प्यते, विकल्पेन भवति। इट् आगमः वैकल्प्यते। धातुः पूङ् धातुः वेट् भवति त्वा प्रत्यय तथा निष्ठा प्रत्यय विषये। निष्ठा प्रत्ययः
तथा त्वा प्रत्ययस्य निष्ठाप्रत्ययस्य विषये इटागमः त्वा-प्रत्ययस्य वैकल्प्येन भवति, विकल्पेन भवति, वैकल्प्यते, अवगम्यते। अतः रूपद्वयं भवति। ओके, अंडरस्टैंड? ओके, अनन्तरं फोर्थ पॉइंट, अजन्त धातूनां के धातवः पश्यतु। दरिद्रा धातुः, दरिद्रा अनेकाश् धातुः, दरिद्रा, श्वी, दीङ्, शीङ्, जृ इति एतेषां कति धातवः? पञ्च धातवः। दरिद्रा, श्वी, दीङ्, शीङ्, जृ इति एतेषां पञ्च अजन्त धातूनां कति धातवः सन्ति? पञ्च। पञ्च अजन्त धातूनां परस्य त्वा-प्रत्ययस्य इटागमः भवति एव। यद्यपि श्वी धातुः डीङ् धातुः एते अत्र पश्यतु। श्वी इकारान्त धातुः, डीङ् धातुः, शीङ् धातुः, जृ एते अत्र उक्तं। कुत्र? शीङ् धातुः कति ईकारान्त अत्र उक्तं किल? सेट् धातुः। तदेव अत्रापि पुनः एकवारम् उक्तं। शीङ् धातुः सेट् धातुः, डीङ् धातुः सेट् धातुः, श्वी धातुः सेट् धातुः। तथा दरिद्रा इति सः अपि धातु, दरिद्रा धातुः अपि एते धातवः सेट् धातवः एव। अवगम्यते? सेट् धातवः एव। एतेषां धातूनां त्वा-प्रत्ययस्य इटः भवति एव। इटः नित्यं भवति एव। अत्र उकारान्त धातूनां यु धातोः, रु धातोः, रु एतेषां धातूनां कृते त्वा-प्रत्ययस्य इट् भवति वा न भवति? न भवति। न भवति। उगन्तत्वात् किल? उगन्तत्वात् एतेषां धातूनाम् इटः न भवति। शीङ् इति अत्र उक्तं। यत् उक्तं तदेव पुनः तत् अत्र लिखितं। दरिद्रा इति दरिद्रा धातुः अपि यद्यपि अनेकाश् धातुः, कुत्रचित् दरिद्रा धातोः इट् आगमः विकल्प्यते, किन्तु अत्र इट् आगमः अवश्यं भवति एव। नित्य इट् आगमः, न तु अत्र वैकल्प्यत्वम् अत्र न भवति। इट् आगमः भवति एव। नित्य इट् आगमः भवति एव। अंडर्स्टैंड? इट् आगमः अवश्यं भवति, ज्ञातव्यम् एतेषां धातूनां। यदा श्वी धातुः वर्णार्थं पश्यतु। श्वी प्लस् त्वा-प्रत्ययं योजयित्वा श्वी प्लस् सेट् कृत्वा रूपं किं वदतु? श्वयित्वा। सेट् त्वा कित् न भवति, कित्वं न भवति। अतः श्वी श्वे भवति। अनन्तरं वित्वा अङ्गकार्यं भवति एव, कृत्वा श्वयित्वा इति रूपम्। श्वयित्वा इति रूपम्। निष्ठारूपं किं? श्वी प्लस् ता प्रत्ययः। वदतु निष्ठारूपं। ज्योतिजी पूर्वं दृष्टं श्वी धातोः निष्ठारूपं।
श्वी प्लस त प्रत्यय निष्ठारूपं तत्र धातुः सेट् धातुः श्वी प्लस त श्वी धातुः तुवो श्वी सगैव धातुः किल तत्र किं भवति श्वी धातुः कुत्र अस्ति यजादीनां भुवादिगणधातुः तत्र श्वी धातोः संप्रसारणं कृत्वा शकार प्लस इकार प्लस वकार प्लस सॉरी शकार प्लस वकार प्लस ई प्लस त कित् प्रत्ययः एषः धातुः यजादिगणे वर्तते स्वचि सपि यजादीनां किति इति सूत्रेण तस्य संप्रसारणं भवति उ प्लस ई उ एव अनन्तरम् अस्य हलः इति सूत्रेण दीर्घत्वं तस्य चकार प्लस उ शु धातुः ओदित् धातुः टुओश्वि अतः निष्ठातकारस्य नकारापि आदेशः तेन शून इति रूपं पूर्वं दृष्टं शून किल निष्ठारूपं तु भिन्नरूपं तत् निष्ठाप्रत्ययस्य कृते धातुः अत्र इट् आगमः भवति वा श्वी धातुः न न भवति कथं न भवति श्वी धातुः अत्र श्वी धातु यद्यपि अत्र उक्तं श्वी धातुः इकारान्त धातुः सेट् धातुः किल श्वी धातुः तथापि इटः न भवति निष्ठा प्रत्ययस्य कृते ikara as its letter. इकार as its letter. What ikara as its letter? The second point in nishtha. Two oshvi and dhatus which have ikara as its letter will not support See, it this as is a no. Yeah, you are saying this one. Yes. Dhatu, tuoshvi and dhatu having ikara as it. Yes. Shvi dhatu, ikara is edit dhatu. That is separate. So, I mean, and I'm talking this point. Yes. निष्ठा प्रत्यय परे इटः न भवति यद्यपि श्वी धातु से निष्ठा प्रत्ययस्य कृते अनिट् भवति ता प्रत्ययस्य कृते किम् उक्तम् अत्र ता प्रत्ययस्य नित्यम् इट् भवति एव understand this point, okay? So this is for your recollection. She plus ta shuna bhavati atra निष्ठा प्रत्ययस्य इट न भवति just for our understanding and connecting. This is not easy to remember everything. Only by practice. I also don't remember sometimes. Think. Okay, this is just to show the contrast. Va pratyasya krita it bhavati कित अपि न भवति किन्तु अत्र इट् स्वाप्रत्यय कृते इट् भवति कित् न भवति किन्तु अत्र इट् न भवति प्रत्ययः कित् एव ओके fine we will see those forms in detail later okay then अत्र पश्यतु कति धातवः अत्र पञ्च धातवः पुङ् धातुः एतदपि जुल धातुः एतदपि अजन्त धातुः श्री धातुः तथा उगन्त धातुः जुल धातुः एते एतेषां धातूनां फिफ्थ पॉइंट लास्ट पॉइंट फॉर अजंता एतेषां एतान् धातून् विहाय अन्येषां धातूनां विषये
त्वा प्रत्ययस्य इट् आगमः न भवति. Please note. Okay, Mm. Mm. 5 points. Mm. श्री धातु and uganta धातु कित प्रत्यय पर इट न भवति. Number 1. Mm. And jru dhatu, vrash dhatu already covered, which are uganta dhatu, right? I mean jru dhatu, uganta dhatu. Jru dhatu, uganta dhatu. So therefore, and pung dhatu, tadapi pu uganta eva. Mm. That itagama na bhavati iti uktam, kintu atra vaikalpyate, right? Mm. Mm. Understand? Yes. So all these points are connected, yes or no? Mm. These points here, pung dhatu is uganta dhatu. Kit pratyay pare itaha nishidyate, kintu atra vaikalpyate. तद्वत् जृ धातु उगन्त धातु अत्र इटगमा एतेन सूत्रेण I mean नियमेन निषिद्धः किन्तु अत्र विहितः. So अत्र दरिद्र अनेकाः धातुः, then श्वी एते धातवः सेट् धातवः एव, right? एते धातवः यद्यपि सेट्, but श्वी धातुः निष्ठा प्रत्ययस्य कृते इटागमः न भवति, त्वा प्रत्ययस्य कृते भवति. So that's why I pointed out daridra iti etesham panchadhatunam tva pratyase it agama. It is mandatory. It will come. Okay. So we can say etan dhatun vigaya, whatever other dhatus are there. Then it agama bhavati va na bhavati, na bhavati. Then finally this is not a rule. We can infer because when it agama will come, when it will not come is uktam. When itagama will come, when it will not come, whatever the rules are there, it is set. But in case of other dhatus, itagama will not be ordained. Simple. Itagama na bhavati. Okay, it means you check any dhatu, any ajanta dhatu you take. Dhatu must be anit dhatu. Any dhatu you can take. Want example? There are so many ajanta dhatus. Gra dhatu, for example. Gra dhatu, akaranta dhatu. Setva anitva. Akaranta dhatus are not covered in the list at all. This list, akaranta dhatus are not there. Therefore, anit only. So that's what I have written. Etan dhatun vihaya. So akaranta dhatu. Example, gra dhatu. So gra plus tva would be gra plus tva. Gra tva. Okay. So any other dhatus. Shri dhatu, for example. Shri. Shri dhatu, which is here. It is there or not here? Shri. Shri dhatu is here. Now, what is the form of Shri dhatu? Nishtha pratyaya rupam. Shri dhatu, which is not covered by, okay, Shri dhatu already said, right? Shri dhatu already is uktam. Shri dhatu itaha na bhavati. Set dhatu itaha na bhavati iti uktam. So that is leave it. Already it is covered. And some other dhatu. Like bhu dhatu. Okay, our example. Bhu dhatu you take. Bhu dhatu rupa. Bhu plus tva. Ukara anta dhatavaha. Bhu dhatu. Bhu dhatu is it covered in the avali. Bhu dhatu. Ukara anta dhatavaha. Save ukara anta dhatavaha. Set. Set eva, right? Ukara anta dhatus are set. Bhu plus ta pratyaya. Bhutaha. Why? Because ukaranta dhatus are set and kit pratyaya pare uganta dhatus, right? Therefore, itagama is nishiddhaha, right? That's why nishtha pratyaya we have bhutaha. And here also same takaradi pratyaya, kit pratyaya. With kit pratyaya, tva pratyaya follows. That also will be itagamaha
न Bhutva. bhavati eva, right? Therefore, bhutaha form is bhu plus tva, bhutva. So any other dhatu you take which are not covered here, that will come under this category. It agamaha na bhavati. Rikaranta dhatu, for example, tru dhatu also you take. Tru dhatu, rikaranta dhatu. Is it covered here? Is it set or on it? I mean, covering means here just you see. Set or on, wait, or on it. Set. Set dhatu. So therefore, itagama will must come. But rikaranta, is it not covered in Ugit? Yes. Therefore, Mm. itagama Na bhavati. na No, bhavati. So therefore, what is the form then? Tritva. Tru plus tva. Trutva. No. Rikara Isn't will be it replaced Tirtva? by Rutaha. That Ru will be replaced by Ir. Don't forget that. Tirtva. Then Tva. Then Repa preceded by this Rasvaikara. That becomes Dirga. All these are Dirgha. Bandiru. Tirtva. Mm. Mm. Nrityam Tirtva. Comes in Upanishad. Mm. Right? Mm. Tru dhatu, rukara dhatu, first we have to do, ru is replaced by ir, rukara. Mm. Yes, Mm. that we have seen. Okay, Yes. remember. Mm. And if it is oshtya pura, then it will be replaced by ur. Mm. Like pru, for example, pru dhatu. Ru preceded Urtva. by oshtya varna. Then ru will be replaced by pur. Mm. But, I mean, who is replaced by? Ru is replaced by ur. Mm. Then when we have ta pratyaya, then particular conjugation, okay. Then this repa followed by hal, and here it is pu becomes dirga pur, and Mm. repa followed by takara gets takara, and then murnanyadesha, therefore purna. Mm. Like that you get, right? Okay. So tru dhatu. What about kru dhatu? Kru dhatu is said on it. It is anit dhatu, Mm. not in the list. Krutva. Therefore it is krutva. Mm. So these dhatus are covered, right? Etan dhatun vihaya, anyeshan dhatunam vishaye tva pratyaya hitava na bhavati. Understand? Mm. So for Ajanta, you have to remember only these points. Mm. You can put in a table format, whatever it is, right? Mm. Understand? Yes. Now, Alanta Dhatus, that we have to see. Alanta Dhatu is Alanta Dhatoho Vishaye. Then there we have to see one by one. Some rules we have to copy paste from Nishtha. Like for example, please see. It's missing a lot. It is yeah. Takaradi Adadatuka Pratyaya. Pratyaya Takaradi. Following the dhatus will take itagama optionally. Mm. This is a rule. Wherever itagama is ordained optionally, then for Nishtha Pratyaya, it will not be. For Nishtha Pratyaya, itagama will not come. Mm. Okay, we are not discussing Nishtha. You understand? Mm. Takaradi Pratyaya for the following dhatus will take itagama optionally. For Nishtha Pratyaya, we have another rule. Wherever itagama is ordained optionally in the Vyakarana Shastram, then when Nishtha Pratyaya follows, the Nitagama is negated. Where there is optionality, then there is no optionality for Nishtha. Mm. Now we are dealing with Tva Pratyaya. Therefore, Nitagama will be optional. Mm. Parallelly, Nishtha Pratyaya also I am covering, I am revising, okay? So you can recall. So therefore, you can do right. So those dhatus are sixth conjugation. So Tudadigana dhatu nam Kete, if you ask, Ish dhatu,
ish, sakh, lub, then rush, rish. Iti ityete sham pancha kati dhatu pancha tudadigana dhatunam takaradi ardha dhatuka pratyaya pare it agamaha vikalpena bhavati iti rule sutram, which is number I have written the 7 to 48. Okay. So by this rule, ta pratyaya being takaradi, ta pratyaya to takaradi adadatuka pratyaya. Therefore, this rule will apply. Ataha yataha tva pratyaya takaradi pratyaya ataha yeshah niyamaha ataha itagamaha vikalpa itagamaha va vikalpena bhavati. Okay. Good note. Follow, right? So therefore, only 5 dhatus. We can see the form. So ish plus tva. Ishtva, ishitva. So with the it, without it. So ish plus tva. So therefore, with the itva and just a tva, 2 forms. So therefore, it will be, when it is said, then what will happen? Ishitva. No. Kitvam will be lifted. Therefore, yeshitva. Ishitva. When tva pratyaya is there, kitvam will be there. There we can apply ishtva. Therefore, 2 forms. Am I right? Yeah. Itagama is optional. Yes. Then itva and itva. When itagama is there, then itvam will not be there. Okay. Then I think it's correct only. Must be 2 forms. I think we have. Must be 2 forms. Okay. So tva pratyaya eshitva iti rupam, 1 rupam. And ishdhatu is okay. That only tudadi. Please note this. Dhatu is in many conjugation, huh? Which is in the tudadi conjugation. Also, it is there in the divadi also. So we are talking about tudadi, not divadi dhatu. So if you see in Kridantarupa Manjari divadi, you will not get this form. You have to see the correct form. So therefore, 2 forms. Ishtva, yeshitva is correct. Tudadi gana dhatu. Not divadi. Divadi is that we will have only divadi. You will have how many forms? Divadi gana dhatu ishtatu is said dhatu only. Therefore, you will have eshitva, only 1 rupam. But here, 2 rupams. Okay. Please note. Similarly, the other dhatus, 5 dhatus. So ish and sakh, lub. From that only we get loba, rush, and rish. You can easily guess the form. What will be the form of sakh? Sakh plus tva. One form is itagama. Angakari, kitvam will be lifted, but angakari are not possible. Not bhavati. Therefore, sakitva. Other one, sakh plus tva. No, think and tell. Think and do, because we know. Huh? Think and tell. We have seen. It is hakaranta dhatu. Therefore, followed by jal letter. Dhatvam will happen. Dhatvam will happen. Sad. Then tva.
then Dattvam will happen, Dva. Then Shtutvam will happen, Shtutva. Dva. Then this will become Lopaha and this will become So. Sodum, Vodum, remember. Becomes Mm. so. Sodva. Therefore, Sodva, having tolerated. Lubdhatu. Lubdhatu, when that will become Lobitva. Lobhitva. Other one Lubdva. is Lubdva. With the Tva Pratyaya, the form will be Lub. Think until Lub plus Tva. Tva will become So, Dva. Then Lub. Bakara. Lubdva. this Lubdhatu. Lubdhatu, just to see some below, which are above what we have seen, Lubdhatu. Somewhere we have seen Lubdhatu. In the, I think we have not covered 1 minute. Udadikana Lubdhatu. We saw it in Nishtha. Some rule in the first chapter, second section. 1 minute, let me check the Sutra Pata. So one special, when list of dhatus, in the dhatu, this dhatu must be there. Let me check. I'm checking the Sutra Pata. So you can now, yes, I'll show you what I'm doing. First chapter, second section, where only these things are there. So, Lubdhatu. Okay. You remember one rule I taught, in the last class only I taught. Okay. I just, by seeing that, it suddenly came to my mind. It is there here itself. I'll show you if you want. Here, last class we saw, you can recollect. Raloho vipadad haladhe sanscha. Remember this? Ral pratyahara. Last class we saw one. So is it not a ral? Why is that? I wrote, explain that elaborately here. Ral. Where is that ral pratyahara? Ukara Upada. Yeah, here it is, Ralanta. 12. A said tva pratyaya will be optionally kit when preceded by a dhatu beginning with hal and ending with ral, having either ikara or ukara, right? Therefore, lubdhatu, like here itself we can write lubdhatu. Form will be with the ittagama, with the it we have two forms, without ittagama one form. So lub will become lub plus tva. This is a ralanta, haladi, and having ukara as its upada, right? Then nishta, this tva pratyaya which is said, therefore kitvam will be optional. Therefore, it will be lobitva is one form, other form is lubitva. But this dhatu, lub dhatu, now what we are seeing, because it is in this lub dhatu, ittagama itself is optional. Therefore, we have with it two forms, lobitva and lubitva. Now, without it, then the form would be lub plus tva. You understand? Lub plus tva will be, then dattam will happen, then jastam will happen, lubdva, you can say lubdva is a form.
Understand? 3 forms. Mm. So we have to see whether this is a ral. These are not ral because shakara, sibilants, not covered in ral pratyahara. Therefore, we will have rush plus twa, roshitva, ro become Roshitva. roshitva, right? Mm. Ro become roshitva. Other one is Rushtva. rushtva, roshitva, rushtva, right? Mm. Here, but this also, this also rule which is there we have seen. Rush also will take ittagama optionally where one list of dhatus. Where it is. Let me start to. I'm making sure whether it is. Yeah, Rushdhatu, the Sutra Pata. Maybe we have not seen. Ral Shasa Sir Hal. Oh, Rushi is also Ral only. Sorry. Why I said Shamitam? I did a mistake. Huh? Shamitam. Rushi also Shakara, right? Shakara is a part of Ral only. Ral means it covers up to all the consonants except Yava, right? So this is also Ral. Therefore, here how we applied. Same thing here also it will come for these two. So with Ittagama, we'll have 2 forms. One is Roshitva. Kitvam will be optional. Other one will be Rishitva. Other one with no Ittagama, Rushta. Okay, Shmitam. This is some, because I myself said something and wrong conclusion. Then, sorry. Rushda to Rush Shakara is a Ral Pratyahara, right? Therefore, 3 forms. Similarly, here also, Rish plus Twa with Ittagama, Reshitva. Other one is no Kitvam. Therefore, it is Rishitva, right? Other one is Rishtva. The 3 rupams. Understand? All the 5 are done. Okay, I think you will stop it. Follow, right? Understand? Yes, Guruji. So this is Alanta Dhatu. One similarly, some are there. I think this is the main. So once we do, I think after that we can take Dhatu and then do the forms. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. Dhanyavadaha, Guruji. धन्यवाद गुरुजी.